स्वास्थ्यकर्मिभ्यः कोरोना योद्धृभ्यः गंभीरव्याधिग्रस्तेभ्यः वरिष्ठनागरिकेभ्यश्च अद्य प्रभृति विशिष्टसूच्यौषधानाम् एका मात्रा प्रदास्यते। विशिष्टसूच्यौषधानाम् एषा एका मात्रा तेभ्यः एव प्रदास्यते ये सूच्यौषधानां द्वितीया मात्रा 9 मासेभ्यः पूर्वमेव प्राप्तवन्तः। कोविड-19 प्रकरणेषु वृद्धिः जायते। राज्यैः केन्द्रशासितप्रदेशैः च कृतः प्रतिबन्धः। प्रधानमन्त्रिणा उक्तं यत् कोरोनायाः स्थितिम् अभिलक्ष्य सार्वजनिक स्वास्थ्य प्रतिक्रियायां चर्चां कर्तुं मुख्यमन्त्रिभिः सह एकम् उपवेशनं भवेत्। सर्वोच्च न्यायालयः करिष्यति पंजाब राज्यस्य फिरोजपुर यात्रावधौ प्रधानमन्त्रिणः मोदिनः सुरक्षायाम् अनवधानस्य अन्वीक्षणस्य याचिकायां वादश्रवणम्। याचिकायाम् एतत् सुनिश्चेतुं विशिष्टान्वीक्षणस्य याचनं कृतं यतो हि भविष्ये इत्थं घटना न भूयात्। जम्मूकश्मीरे कुलगाम जनपदस्य हसनपुरा क्षेत्रे ह्यः सुरक्षाबलैः सह जाते एकस्मिन् संघर्षे 2 आततायिनौ निहतौ। घटनास्थलात् प्रचुरमात्रायां विस्फोटकैः सह आपत्तिजनकसामग्र्यः अस्त्रशस्त्राणि च सम्प्राप्तानि सन्ति। प्रथम स्टार्टअप इंडिया नवाचार सप्ताहः अद्य आरभ्यते। अमृत महोत्सवान्तर्गतं नवाचार सप्ताहस्य आयोजनं देशे उद्यमितायाः विकासस्य विभिन्न परिप्रेक्ष्याणां करिष्यते प्रदर्शनम्। अभिवादये, अहमस्मि ऋचा। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। स्वास्थ्य कर्मिभ्यः कोरोना योद्धृभ्यः गंभीर व्याधिग्रस्तेभ्यः वरिष्ठ नागरिकेभ्यश्च अद्य प्रभृतिः विशिष्ट सूच्यौषधानाम् एका मात्रा प्रदास्यते। एतस्य कृते नूतन पञ्जीकरणस्य आवश्यकता न भविष्यति। ये जनाः सूच्यौषधानां मात्राद्वयं प्राप्तवन्तः ते सूच्यौषधीकरणकेन्द्रं सम्प्राप्य विशिष्ट सूच्यौषधस्य एकां मात्रां प्राप्तुं शक्नुवन्ति उत वा पञ्जीकरणं कर्तुं शक्नुवन्ति। पञ्जीकरणस्य प्रक्रिया ह्यस्तनदिवसात् आरब्धा। प्रशासनेन 1 कोटितः अपि अधिक स्वास्थ्यकर्मिभ्यः वरिष्ठ नागरिकेभ्यः च तेषां सूच्यौषधीकरणस्य प्रिकॉशन डोज इत्येतस्यै विशिष्टमात्रायै सन्देशाः अपि प्रेषिताः। केन्द्रीय स्वास्थ्य मंत्री डॉक्टर मनसुखः मांडवीयाः एकस्मिन् ट्वीट सन्देशे लिखितवान् यत् 1 कोट्यधिकेभ्यः स्वास्थ्यकर्मिभ्यः अग्रिमपङ्क्त्याः कार्यकर्तृभ्यः अपि च 60+ जनेभ्यः विशिष्ट सूच्यौषधानां कृते सन्देशाः प्रेषिताः। कोविन इत्येतस्मिन् पटले सूच्यौषधस्य एतस्यै विशिष्ट मात्रायै प्रक्रिया अपि आरब्धा। देशे कोरोनायाः स्थितिमालक्ष्य प्रधानमन्त्रिणा एकस्य उच्चस्तरीयस्य समीक्षणोपवेशनस्य अध्यक्षता कृता। एतस्मिन् उपवेशने केन्द्रीय गृहमन्त्री अमित शाहः, स्वास्थ्यमन्त्री मनसुख मांडवीयाः, स्वास्थ्य सचिवः, अन्यजनाः च सम्मिलिताः अभवन्। प्रधानमन्त्री स्वास्थ्यस्य जनपदस्तरीयाः आधारभूतसंरचनाः सुनिश्चेतुं बलं दत्तवान्। प्रधानमन्त्री युवजनानां सूच्यौषधीकरणस्य गतिप्रवर्धनविषये निर्देशान् दत्तवान्। ओमिक्रॉन इत्येतत् नूतनस्वरूपम् अभिलक्ष्य प्रधानमन्त्रिणा प्रतिदर्श परीक्षणविषये जीनोम सीक्वेन्सिंग इत्येतस्याः प्रक्रियायाः आवश्यकताविषये च बलं प्रदत्तम्। सममेव उपवेशने प्रधानमन्त्री सामान्य रोगिभ्यः ग्रामीणक्षेत्राणां जनेभ्यश्च औषधीनाम् उपलब्धतां सुनिश्चेतुं बलं दत्तवान्। तत्रैव कोविड-19 इत्येतस्याः महामार्याः रक्षायै उपयुक्तव्यवहारविषये अपि प्रधानमन्त्री उक्तवान्। उपवेशनस्य समये स्वास्थ्य सचिवः विस्तारेण सर्वाः सूचनाः दत्तवान्। स्वास्थ्य सचिवेन कथितं यत् कथं केन्द्र प्रशासनं राज्येभ्यः साहाय्यं ददाति। ध्यानास्पदं तथ्यमिदं यत् एकस्मिन् सप्ताहे एव 15 तः 18 वयोवर्गीयाणां 31% किशोरजनानां सूच्यौषधीकरणं सञ्जातम्।
देशे राष्ट्रव्यापी सूच्यौषधप्रदानाभियानान्तर्गतम् अधुना यावत् 95,150,000 कोरोनारोधी सूच्यौषधानि जनेभ्यः प्रदत्तानि। अद्यारभ्य अस्याभियानान्तर्गतं स्वास्थ्यकर्मिभ्यः, कोरोनायोद्धेभ्यः, गम्भीरव्याधिग्रस्तेभ्यः, वरिष्ठनागरिकेभ्यश्च विशिष्टसूच्यौषधानाम् एका मात्रा प्रदास्यते। दिल्ल्यां कोरोना संक्रमणं जवीया गत्या प्रवर्धतेतराम्। स्वास्थ्य विभागेन संसूचितं यत् विगते अहोरात्रे 1,50,772 नूतन प्रकरणानि पञ्जीकृतानि। सममेव 17 जनाः मृत्युम् उपगताः। दिल्ल्यां संक्रमणमितिः 5.3% सञ्जाता। महाराष्ट्रे कोरोना संक्रमणेषु अपि च नवप्रकरण ओमिक्रॉन इत्यस्य प्रकरणेषु वृद्धिः जाता। महाराष्ट्रे विगते अहोरात्रे 88,344,000 नूतन प्रकरणानि पञ्जीकृतानि। तत्रैव 1,50,315,000 जनाः स्वस्थीभूताः, 12 जनाः कालकवलिताः। अशेषे हि देशे कोरोना संक्रमणस्य नव प्रकरण ओमिक्रॉन इत्यस्य साम्प्रतं यावत् आहत्य 23,600,300 प्रकरणानि पञ्जीकृतानि। स्वास्थ्य मन्त्रालयानुसारेण एतस्मिन् 9,400,000 जनाः स्वस्थीभूताः। ओमिक्रॉन संक्रमणस्य सर्वाधिकानि 9,100 प्रकरणानि महाराष्ट्रे सन्ति। तत्रैव दिल्ल्यां साम्प्रतं यावत् 13,500 प्रकरणानि पञ्जीकृतानि। अपि च कर्णाटके 1,44,400 प्रकरणानि पञ्जीकृतानि। देशे कोरोना संक्रमणस्य प्रकरणेषु वृद्धिः जाता। गत 24 होरासु कोरोना संक्रमणस्य 32,649,000 नूतन प्रकरणानि पञ्जीकृतानि। सममेव 63,840,000 जनाः स्वस्थीभूताः, अथ च 27,300 जनाः कालकवलिताः। अधुना कोरोना संक्रमणस्य आहत्य 11,690,000 सक्रिय प्रकरणानि सन्ति। स्वस्थतामितिः 9.8% सञ्जाता। सर्वोच्च न्यायालयः करिष्यति पंजाब राज्यस्य फिरोजपुर यात्रावधौ प्रधानमन्त्रिणः मोदिनः सुरक्षायाम् अनवधानस्य अन्वीक्षणस्य याचिकायां वादश्रवणम्। याचिकायामेतत् सुनिश्चेतुं विशिष्टान्वीक्षणस्य याचनं कृतं, यतोहि भविष्ये इत्थं घटना न भूयात्। जम्मू कश्मीरे कुलगाम जनपदस्य हसनपोरा क्षेत्रे ह्यः सुरक्षाबलैः सह जाते एकस्मिन् संघर्षे 2 आततायिनौ निहतौ। घटनास्थलात् प्रचुरमात्रायां विस्फोटकैः सह आपत्तिजनकसामग्र्यः, अस्त्रशस्त्राणि च सम्प्राप्तानि सन्ति। उद्योग संवर्धन आंतरिक व्यापार विभागः अद्यारभ्य जनवरी मासस्य 16 दिनाङ्कं यावत् स्टार्टअप इंडिया नवाचार सप्ताहस्य आयोजनं कुर्वन् अस्ति। केन्द्रीय वाणिज्योद्योग मन्त्री पीयूष गोयलः एतस्य दृश्य श्रव्य परान्तर्जालीय माध्यमेन आयोजितस्य कार्यक्रमस्य उद्घाटनं करिष्यति। स्वतन्त्रतायाः अमृत महोत्सवान्तर्गतम् आयोजिते नवाचार सप्ताहे देशे उद्यमितायाः विकासस्य विभिन्न परिप्रेक्ष्याणां प्रदर्शनं करिष्यते। नीट पीजी इति स्नातकोत्तर पञ्जीकरण प्रक्रिया जनवरी मासस्य 12 दिनाङ्कतः आरब्धा भविष्यति। एतस्मिन् प्रकरणे सर्वोच्च न्यायालयेन जनवरी मासस्य 7 दिनाङ्के निर्णयः प्रदत्तः, यस्मिन् अविकसितवर्गस्य छात्राणां कृते आर्थिकरूपेण दुर्बलछात्राणां कृते च आरक्षणस्य व्यवस्था कृता। निर्णयान्तर्गतम् अन्याविकसितवर्गस्य छात्रेभ्यः 27% आरक्षणम्, आर्थिकाधारेण छात्रेभ्यः 10% आरक्षणं च प्रदास्येते। ध्यानास्पदं तथ्यमिदं यत् नीट पीजी इत्येषा
स्नातकोत्तरस्तरीया परीक्षा गतवर्षस्य सितंबर मासस्य 11 दिनाङ्के आयोजिता अभवत्। केन्द्रीय स्वास्थ्य मन्त्रिणा एतस्मिन् सन्दर्भे ट्वीट माध्यमेन लिखितं यत् रेजिडेंट डॉक्टर्स इत्येतेभ्यः चिकित्सकेभ्यः स्वास्थ्य मन्त्रालयद्वारा प्रदत्तम् आश्वासानुसारं माननीय सर्वोच्च न्यायालयस्य आदेशस्य अनन्तरं MCC इत्येषा समितिः नीट PG इत्येतस्य स्नातकोत्तर पञ्जीकरण प्रक्रियायाः आरम्भः जनवरी मासस्य 12 दिनाङ्कतः करिष्यति। अनेन कोरोना विरुद्धं प्रवर्तमानं युद्धं सुदृढं भविष्यति। सर्वेभ्यः अभ्यर्थिभ्यः मम शुभकामनाः। सिख संप्रदायस्य दशम गुरोः गुरु गोविंद सिंहस्य प्रकाश पर्वणि प्रधानमन्त्री नरेन्द्र मोदी एकां महत्वपूर्णां घोषणां कृतवान्। प्रधानमन्त्री उक्तवान् यत् गुरु गोविंद सिंहस्य चतुर्णां पुत्राणां मातृभूम्यै जीवनार्पणं स्मरन् तेषां हुतात्म दिवसं दिसम्बर मासस्य 26 दिनाङ्कं प्रतिवर्षं वीर बाल दिवसरूपेण आमानयिष्यते। एतस्मिन् सन्दर्भे प्रधानमन्त्री ट्वीट माध्यमेन लिखितवान् यत् अद्य श्री गुरु गोविंद सिंहस्य प्रकाश पर्वणः पावनावसरे एतत् संसूचयन् अहं गर्वस्य अनुभूतिं करोमि यत् अस्मात् वर्षात् दिसम्बर मासस्य 26 दिनाङ्कं वीर बाल दिवसरूपेण आमानयिष्यते। एषा वीरपुत्राणां त्यागाय उपयुक्ता श्रद्धाञ्जलिः अस्ति। वीर बाल दिवसः तस्मिन् एव दिवसे आमानयिष्यते यस्मिन् दिवसे वीर जोरावर सिंहं वीर फतेह सिंहं च एकस्यां भित्त्यां जीवितरूपेण बद्धौ। अनेन एतौ वीरगतिं सम्प्राप्तौ। एतौ महानुभावौ धर्मस्य महतां सिद्धान्तानां रक्षां कृतवन्तौ। भारतस्य विकासयात्रायां प्रवासी भारतीय समुदायस्य योगदानं संस्मारयितुं रविवासरे प्रवासी भारतीय दिवसम् आमानितः। प्रधानमन्त्री नरेन्द्र मोदी प्रवासी भारतीय दिवसे प्रवासी भारतीयेभ्यः शुभकामनाः वितरितवान्। विदेश मन्त्रालयः अस्मिन् अवसरे आभासीय माध्यमेन प्रवासी भारतीय दिवसस्य सम्मेलनायोजनं कृतवान्। प्रवासीयूनां भूमिकायां प्रवासी भारतीय दिवसे सम्मेलनं सम्बोधयता विदेश राज्यमन्त्री V मुरलीधरनः उक्तवान् यत् प्रौद्योगिक परिवर्तनानां नवीनोपायानां च उपयोगं विधाय युवानः अस्यां दिशि महत्वपूर्णां भूमिकां निभालयन्ति। अस्माकं समाजः विश्वं च कस्यां दिशि गतिशीलमस्ति। कोरोना महामार्याः कारणेन वर्षाद्वयानन्तरम् आयोज्यमाना इंडिया ओपन सुपर 500 इत्येषा बैडमिंटन प्रतिस्पर्धामालिका पुनः संकटापन्ना। भारतस्य द्वौ क्रीडकौ बी साई प्रणीतः ध्रुव रावतः कोरोना संक्रान्तौ जातौ। अनेन उभौ क्रीडकौ प्रतिस्पर्धामालिकायाः बहिर्भूतौ। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।